या कुन्देन्दु तुषारहारधवला या शुभ्रप्रस्ताविता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमां माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापां हस्ते स्फाटिकमालिकां विदधतीं पद्मासन संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। परं बुद्धिर्न सा विद्या विद्याया बुद्धिरुत्तमा बुद्धिहीना विनश्यन्ति यथा ते सिंहकारका। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्तु कर्मणि। क्रोधात् भक्ति सम्मोह सम्मोहात् स्मृतिविभ्रम स्मृतिभ्रंशात् बुद्धिनाशात् बुद्धिनाशात् प्रणश्यति। यदचरति श्रेष्ठ तत्तद्देवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं धर्मस्य तदात्मानं सृजाम्यहं। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे। श्रद्धावान् लभते ज्ञानं ज्ञानं तत्परसेन्द्रियं ज्ञानं लब्ध्वा परां शान्तिं मचिरेणाधिगच्छेत्। अहिंसा सत्यम् अक्रोधः त्यागः शान्तिरपेशुनः दया भूतेषु लोलुप्तं माधवरीरचापलम् तेजस्मादितिशोचं मद्रोहो नातिमानितं भवन्ति सम्पदं देवी मविजातस्य भारत। अनुद्वेगरं वाक्यं सत्यं प्रेरितं च यत् स्वाध्यायवचनं चैव वाङ्मयं तपुच्यते। सौम्यत्वं मौनमात्मविनिग्रह भावसंशुद्धिः मानं समुच्यते। पिबन्ति नद्यः स्वयमेव नाम्ब स्वयं न खादन्ति फलानि वृक्षा नादन्ति शस्यं खलु वारिवाः परोपकाराय सतां विभूत। भवन्ति नम्राः सर्वं फलोद्गमे नवाम्बुभिर्विलोमिनो गणा अनुदता सत्पुरुषा एवश्च परोपकारिणां। पापान् निवारयति योजते हिताय गुहं निगुमति गुणान् प्रकटीकरोति। आपद्गतं च न जहाति ददाति कान् सन्मित्रलक्षणं विदं प्रवदन्ति सन्त। यः प्रीणीये सुचरिते पितरं च पुत्रं यद् भर्तुरे वित्तमिच्छति तत्कलत्रं मित्रमापदि सुखे च संक्रिये एव एतत्त्रयं जगति पुण्यकृतो लभन्ते। उदेति सविता रक्तचास्तमये तथा सम्पत्तौ च विपत्तौ च मेतामेकरूपः। जननी जन्मभूमि च जानकी च जनार्दनं कनकपञ्चैव चकार पञ्चदुर्लभ। गच्छन् पिको याति योजनानां च तान्यपि अगच्छन् वेन तयोपि पदमेकं न गच्छति। न चोरहारं न च राज्यहारं न भ्रातृभाजं न च भारकं वैकर्ते वर्धते नित्यं विद्याधनं सर्वधनं प्रदम्। अल्पानामपि वस्तूनां संगति कार्यसाधिका तृणे गुणत्वमापन्ने पद्यन्ते मत्तदन्तिनः। उत्सवे व्यसने प्राप्ते दुर्भिक्षे शत्रुसङ्कटे राजद्वारे शमशाने च यस्ति च तृणं खादति केदारे जलं पिबति पल्लवने दुग्धं यच्छति लोकेभ्यः धेनुर्नो जननी प्रिया।